अयि देवपुरा किल त्वयि स्वयमुत्थानशये सनन्दये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यतबालकैः समं त्वयि लीलानिरते जगत्पते परसञ्चयवञ्चनक्रुधा तवा मृदो जनमूचुरर्बकाः अयि ते प्रलयावदौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेदिति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमो मृत्साभतव सभक्षिता इति मातृगिरं चिरं विभो विततां त्वं प्रतिजग्निषेहसन् अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभत्सितो मुखं विकसत्पद्मनिभं व्यदारयः अपि मृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यतीदृशः कुहचिद्वदनमम्बुधिः क्वचितो क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजा क्वचित् पुरा ददृशे किन्न तदा त्वदानने कलशाम्बुदिशायिनं पुनः परवैकुण्ठपदादिवासिनं स्वपुरस्य निजार्भकातकात्मकं कविदा त्वां न ददर्श सा मुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अवस्थां जगतां बतातनोत् द्रुततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि मां स्तनमम्बदिशेत्युपासजन् भगवन्नत्यद्भुतबाल पाहि माम् अयि देवपुरा किल त्वयि स्वयमुत्थानशये सनन्दये परिजृम्भणतो व्यपावृते वद